श्री गणेशाय नमः। ओम भद्रं करने भी सुनियाम देवा भद्रं पश्ये मास्त्रहम श्रे रंगे सुस्तमी ये श्रीमदेव जदाये। ओम स्वस्ति न इंद्रो भुजवाहा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सांसु अरिचनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि तं साक्षात् आत्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवाविचान्नमोऽशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तः तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति तं भूमिरापो नलो निलो नवान् तं चत्वारि वाक्पदानि तं गुणत्रयातीतान् त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकान् त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्म त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वम् अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्म भूर्वस्वरूम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरत्राम् अर्धेन्दुलसितम् तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुस्तररूपम् नादसन्धानम् सहिता सन्धि सहिता गणेशविद्या गणकरिषि मित्रगायत्री छन्दा गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुराष्टं पाशमङ्कुशधारिणं रदञ्च वरदं हस्तैर्बिभ्राणं मूषकद्वयं रक्तल्लं मोदरं शूर्पकर्णकं रक्तवाटसं रक्तगन्धामुमित्ताङ्गं रक्तपुष्पैस्तु पूजितं भक्तानुकम्पिनं दैवं जगत्कारणमर्चितम् आविर्भूतं प्रसृष्टादे प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः क्रमतपते नमस्ते अस्तु लम्बोदरायम् एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमः। संयोजिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् मुच्यते सायम् अधियानो दिवसकृतम् पापम् नाशयति प्रातरधियानो रात्रिकृतम् पापम् नाशयति सायम् प्रातः प्रविञ्जानो अपापो भवति सर्वत्राधियानो पविघ्नो भवति धर्मार्थकाममोक्षम् च विन्दति। इदम् असविशीर्षम् अशिष्टाय न देयम् ये यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यम् यम् काममदीते तं तम् अनेन साधयेत् अनेन गणपतिमभिषिञ्चति सौवाग्नी भवति चतुर्था मनस्मन् जपति स विद्यावान् भवति इत्यथर्मवाक्यम् ब्रह्माद्या वर्णम् विद्यात् न बिभेति कदाचनेति यो दुर्वान् पुनर्यजति स वैष्णवपमो भवति यो लादेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यत्साध्यसमिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते।
अष्टौ ब्राह्मणान् सम्यक् ग्राहितवान् सूर्यवर्चस्वी भवति सूर्यग्रहे मा नद्यां प्रतिमा सन्निधो वाजत्वान् सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति ये एवं वेद इत्युपनिषत् ॐ स्थाना भवतु स्थानौ भुनक्तु स्वावीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः।